शुक्लम् वरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये व्यासम् वसिष्ठनप्तारम् शक्तेः श्रोत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातम् तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय। शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कङ्कमर्चन्त प्राप्नुयुर्मान वा शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किम् जपन्मुच्च रे जन्तुर्जन्म संसार बन्धनात् श्रीभीष्म उवाच जगत्प्रभुम् देवदेववनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः स ततोत्थितः स्तमेव नित्यम् भक्त्या पुरुषमव्ययम् ध्यायम् स्तुवम् नमस्यम् च यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम्स्तवैरच्चेन्नरः सदा परमम्यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम्यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूता भूतानाम् यो व्ययप्रिया यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः तथा देवो भगवान् देवकी सुतः अमृतांशुद्भवो बीजम् शक्तिर्देवकी नन्दनः तृसामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभविष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजम् श्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्ख बृन्नन्दकीचक्रीतिकीलकम् शाङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिलक्षोभ्य इति नेत्रम् त्रिसामासामरः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्रनाम, जपे विनियोगः ज्ञानम् श्रीयोर्जनवत् प्रदेशे विलसत् सैकते मौक्तिकाना माला क्लुप्तासनस्थ स्फटिक मणि निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्त पीयूष वर्षैः आनन्दीन पुण्यादरि नरिन गदा शङ्ख पाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वीरसुरनिनश्चन्द्र च नेत्रे कर्णावाशाशिरो द्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखगो भोगि गन्धर्व दैत्यैः चित्रम् रं रम्यदेतम् धृभुवन वपुषुम् विष्णुमीशम् नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजल शयनं पद्मनाभं सुरेशम् विश्वाधारं गगन सदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तम् कमल नयनं योगि हृध्यान गम्यम् वन्दे विष्णुं भव भयहरम् सर्वलोकैकनाथम् मेघश्यामम् पीत कौशेय वासम् श्रीवत्साङ्कम् कौतुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय विष्णुम् वन्दे सर्वलोकैकनाथम् नमः भूभृते अनेकरूपरूपाय रूपाय विष्णवे प्रभविष्णवे, स स सहार कौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् छायायाम् पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुम् श्रीवत् साङ्कित वक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रये विश्वम् विष्णुर्वशत्कारो भूतभव्य प्रभुः भूतकृभूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योग प्रधानपुरुषेश्वरः नारसिंहवपुशीमान् केशवः पुरुषोत्तमः सर्वः शर्वशिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भव नो प्रभव प्रभुरीश्वरः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्पष्टास्थविष्ठस्थविरोद्ध्रुवः अग्राख्यै शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिकुब्धाम पवित्रम् मङ्गलम् परम् ईशान प्राणदप्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमीधन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेशः शरणम् शर्म विश्वरेत प्रजा अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपि रमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संमिदः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरामभ्रुर्विश्वयो निःशुचिश्रवाः अमृतशाश्वतस्थाणुर्वरालोहो महतपाः सर्वतः सर्वविद्वानुर्विश्वक्सेनोजनार्दनः वेदो वेद विदव्यङ्गो वेदाङ्गो वेद वित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राजिष्णुर्भो भोक्ता सहिष्णुर्जगदादिजः द्विजः अनघो विजयो जेता विश्वयो निःपुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः सुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीवानमे आत्मा महादृधृद् महेश्वासो महीभर्ता श्रीनिवासः सतङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदम्पतिः मरिचिद्दमनो सुपर्णो भुजगोत्तमः हिरण्यनाभः सु तपः पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धि मान् स्थिरः अजो दुर्मर्षण शास्ता सुरारिभा गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिष स्रग्ी वाचस्पतिरुदारधीः अग्रणी द्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्र पाद आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अधः संवत्तको भङ्गिरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्व विश्व सत्कर्ता सत्कृतः साधु नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृक्षुषिः सिद्धार्थः सिद्ध सङ्कल्पः सिद्धितः सिद्धि साधनः वृषा ही वृषभो विष्णुर्वृषभर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैक रूपो बृहद्रूपश्यिपि विष्टप्रकाशनः ओजस्तेजोऽद्युतिर प्रकाशात्मा प्रतापनः वृद्ध स्पष्टाक्षरो मन्त्रश्चन्द्राम् शुर्भास्कर द्युतिः अमृताम् शुद्धवो भानुः शश बिन्धुः सुरेश्वरः औषधम् जगदस्य सेतुः सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रद प्रभुः युगादिकृद्युगामत्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नघुषो वृषः क्रोधः क्रोधकृकर्ता विश्वबाहुर्महीधरः अच्युत प्रथिथ प्राण प्राणरो वासवानुजः अपाम् निधिरदिष्टानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्द धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौरिर्जनेश्वरः अनुकूलश्च तावर्तः पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृद् महर्द्धिर्वृद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभावो वेगवानमिताशनः उद्भवः क्षोभणो देवश्रीगर्भपरमेश्वरः श्रीगर्भः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परधिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नेयोनयोनयः ने वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणदप्रणव पृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोऽक्षजः ऋतुः सुदर्शनकार परमेष्ठीपरिग्रहः उग्रत् संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थ भूर्धर्मयूपो भूर्धर्म यूपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञयिज्ञो मेज्ञश्च क्रतुः सत्रम् सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस् सुमुखः सूक्ष्म सुघोषः सुखरः सु मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापी नैकात्मा नैक कर्म वत्सरो वत्सरो वत्सी रत्नोधलीश्वरः धर्म कुग् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिलेमिः सप्तस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्त्रा कपिन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजिक्पुरु विनयो जयः सत्य सन्धो दाशार्घः सात्व जीवो विनयिता साक्षी मुन्दो विर विक्रमः अम्भो निधिरनन्तात्मा महो धधिशयोन्तकः अजो महार्घ स्वाभाव्यो जिरामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्य धर्मात्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपुरस्त्रि दशाध्यक्षो महावराहो महा गोविन्दः सुषेणः कनकङ्गनी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गो जितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भरहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सप्तमः षण्खण्ड परशुर् दारुणो द्रविण प्रदः दिवस्पृक् सर्व दृग्सो वाचस्पति रयो निजः त्रिसामासाम गत्साम निर्वाणम् भेषजम् भिषज सन्न्यास कृच्छम निष्ठा शान्तिः परायणम् शुभाङ्गः शान्ति कुमुदः कुवलेशयः गोहितो गोपदे गोप्ता वृष भाक्षो वृष प्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेम कृत् शिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमताम्बरः श्रीर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमा लोक स्वक्ष स्वङ्गश्चतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्माविधे त्मा सत्यैर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अच्युष्मानच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नोमित विक्रमः काल वीरः शौरिशूर जनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवक्क्येशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकमो महाकर्मा महातेजामहोरगः महाकर्तुर्मयज्ञ महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूनः पूरयिता पुण्यः पुण्यकीर्तिररामयः मनोजवस्तीर्थधरो था वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमलाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयोर्लः दर्पः दर्पदो दृतो दुर्धरो चापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिः शतानः एको नैकः स भक्तः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो वर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरधा विषमः शून्यो घृता क्षीरचरश्चरः अमानीमानदो मान्यो लोकस्वामी स्वामी सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो सर्व प्रग्रहो निग्रहो व्यग्रो गदाग्रजः दुर्बाहुश्च चतुर चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर चतुर चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरदिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गतन्तुस्तम् तु वर्धनः इन्द्रकर्मा महाकर्मा कृत कृतागमः उद्भवः सुन्दरः सुन्दरो रत्र नाभः सुलोचनः अर्को वाजस शृङ्गी जयन्तः सर्वविद्यी सुवर्णबिन्दु सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्यपावनोऽलः अमृताशोऽमृत वपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतसिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरोश्च तश्चाणूरान्ध्रे शूदनः सहस्रार्चित् सप्त ऋस्सप्तैधाः सप्तवाहनः अमूर्तिरन् घोचिन्त्यो भय हृद्भयनाशनः अनुबृहत् कृष महान् अदृत स्वभृत स्वास्य प्राग्वंशो वंश भारभृत्कथितो योगी योगीशः सर्वता आश्रम श्रवणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दायिता गमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्य धर्मपरायणः अभिप्राय विहाय स गर्ज्योतिः सुरुचित्पुत भुग् सूर्यः सवितार विलोचनः अनन्तो हुत भुद्भोक्त्रा सुभदो नैगजोऽग्रजः अनिर्विण्णः सदामर्षी लोकाधिष्ठानमद्भुतः सनात्सनातनतमत्कपिलकपिरव्ययः स्वस्ति दः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोद्र कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूर दक्षो, दक्षो दक्षिणः क्षमिणाम् वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः पुत्र उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्रनाशनः वीरः रक्षः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशोऽव्यादिशो दिशः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरङ्गदः जननो जन भीमपराक्रमः भीम पराक्रमः आधार निलयो धाता पुष्पहास प्रजागरः ऊर्ध्वर सपथाचार प्राणरप्रणवप्रणः प्रमाणम् प्राणनिलय प्राणभृप्राणजीवनः तत्त्वम् तत्र विदेकात्मा भूर्भुवः स्वस्थरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपदिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञे यज्ञ भुव्यज्ञसाधनः यज्ञान्तकृद्यज्ञ गुह्य एव च आत्मयो निः जातो वैखाणः सामगायनः देवकीनन्दन क्षितीश पापनाशनः शङ्ख तथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधवोन्नमयति वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वरमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदम् कीर्तनी यस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानामशेषेण प्रकीर्तितम् य इदम् शृणुयान् नित्यम् यश्चापि परिकीर्तये नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रैः च मानवः वेदान्त ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धस्य सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् भक्तिमान्यः सदोत्थाय शुचिस्तद्गत सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलाम् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयम् क्वचिदाप्नोति वीर्यम् तेजश्च विन्द्रति भवत्य रोगोद्युगिमान् वररूपगुणान्वितः रोगाक्तोमुच्यते रोगाद्बद्धोमुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नः आपदः दुर्गान्यतितरत्याशु पुरुष पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा यातिर्ब्रह्म सनातनम् न वासुदेव भक्तानामशुभम् विद्यते क्वचित् जन्म मृत्युजरा व्याधिभयम् नैवोपजायते इमंस्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुख क्षान्तिः श्रीधृति स्मृति कीर्तिभिः न क्रोधो न जमात्सर्यम् न लोभो न शुभा मतिः भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे द्यौस चन्द्रार्क दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुर गन्धर्वम् स यक्षोरज जगत्पशे वत्ततेदम् कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वम् तेजो धृतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमम् चेदम् जयन्नारायणोद्भवम् योगो ज्ञानम् तथा सांख्यं ख्यम् विद्या शिल्पादि कर्म च विज्ञानमेतत् सर्वम् जनाद् एको स्त्री लोकान् व्याप्यभूतात्मा भुङ्क्ते विश्वभुवव्ययः इमं स्तलम् भगवतो विष्णो व्यासेन कीर्तितम् परेद्य इच्छेत् पुरुष श्रेयत् प्राप्तुम् सुखानि च विश्वेश्वर भजम् देवम् जगत् प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न यान्ति पराभवम् अर्जुनोवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् त्राता भव जनार्दन श्रीभगवानुवाच यो माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयोन्नम इति व्यास वासनाद् वासुदेवस्य वासिदम् भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते वासुदेव नमोस्तुत ॐ नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहम् प्रभो ईश्वरोवाच श्रीराम राम रामे तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्र नाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम नाम तत्तुल्यम् राम नाम वरानने राम नाम वरान नमोन्नम इति ब्रह्मो नमोऽस्त्वनन्ताय सहस्रमूर्तये मूर्तये सहस्र पादाक्षि पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे कोटियुग धारिणे नमोन्नम इति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानि निर्मतिर्मम श्री भगवानुवाच अनन्याश्चिन्तयन्तो मा ये जना पयुपासते तेषाम् नित्याभियुक्तानां योग क्षेमम् परित्राणाय साधूनाम् विनाशाय च दुष्कृतम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णाश्च शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमाना सङ्कीर्त्य नारायण शब्द मात्रम् विमुक्त दुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायति समर्पयामि